श्रीगणेशाय नमः। अथ श्री विष्णु मृत्युंजय स्तोत्रम्। ॐ नमो भगवते मृत्युंजयाय। ततो विष्णुवर्पितमना मार्कण्डेयो महामतिः तुष्टाव प्रणतो भूत्वा देवदेवं जनार्दनं विष्णुनैवोपदिष्टं तु स्तोत्रं कर्णे महामनाः सम्भावितेन मनसा तेन तुष्टाव माधवम्। ॐ नमो भगवते वासुदेवाय। मार्कण्डेय उवाच। नारायणं सहस्राक्षं पद्मनाभं पुरातनं प्रणतोऽस्मि हृषीकेशं किं मे मृत्युः करिष्यति। गोविन्दं पुण्डरीकाक्षम् अनन्तमजमव्ययं केशवं च प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। वासुदेवं जगद्योनिं भानुवर्णमतीन्द्रियं दामोदरं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। शङ्खचक्रधरं देवं छन्नरूपिणमव्ययम् अधोक्षजं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। वाराहं वामनं विष्णुं नरसिंहं जनार्दनं माधवं च प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। पुरुषं पुष्करं पुण्यं क्षेमबीजं जगत्पतिं लोकनाथं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। भूतात्मानं महात्मानं जगद्योनिमयोनिजं विश्वरूपं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। सहस्रशिरसं देवं व्यक्ताव्यक्तं सनातनं महायोगं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। इत्युदीरितमाकर्ण्य स्तोत्रं तस्य महात्मनः अपयातस्ततो मृत्युर्विष्णुदूतैश्च पीडितः इति तेन जितो मृत्युर्मार्कण्डेयेन धीमता। प्रसन्ने पुण्डरीकाक्षे नृसिंहे नास्ति दुर्लभं मृत्युञ्जयमिदं पुण्यं मृत्युप्रशमनं शुभं। मार्कण्डेयहितार्थाय स्वयं विष्णुरुवाचः। य इदं पठते भक्त्या त्रिकालं नियतः शुचिः नाकाले तस्य मृत्युः स्यान् नरस्याच्युतचेतसः। हृत्पद्ममध्ये पुरुषं पुराणं नारायणं शाश्वतमादिदेवं सञ्चित्य सूर्यादपि राजमानं मृत्युं स योगी जितवांस्तदैव। अथ श्री राधाकृष्ण स्तोत्रम्। धर्म उवाच। मातर्जानीहि मां धर्मं धर्मज्ञानां गुरुर्गुरुं परस्त्रीमातृबुद्धिं च कुर्वन्तं सन्ततं सति। अहं तवान्तर्विज्ञातुम् आगतस्तव सन्निधिं युष्माकं च मनो जाने तथापि दैवबोधितः। कृतं मे दमनं साध्वी न विरुद्धं यथोचितं शास्तिः समुत्पथस्थानामीश्वरेण विनिर्मिता। धर्मं स्वधर्मं विज्ञातुं कालं कलयितुं क्षमः विधातारं संविधातुं तस्मै कृष्णाय ते नमः। संहर्तुं यः क्षमः काले संहर्तारं भवं विभुः स्रष्टारं लीलया स्रष्टुं तस्मै कृष्णाय ते नमः। शत्रुं विधातुं मित्रं च सुप्रीतिं कलहं क्षमः स्रष्टुं नष्टुं तदेवं च तस्मै कृष्णाय ते नमः। शापं प्रदातुं सर्वांश्च सुखदुःखवरान् क्षमः। सम्पदं विपदं यो हि तस्मै कृष्णाय ते नमः। प्रकृतिर्निर्मिता येन महाविष्णुश्च निर्मितः। ब्रह्मविष्णुमहेशाद्यास्तस्मै कृष्णाय ते नमः। येन शुक्लीकृतं क्षीरं जलं शीतं कृतं पुरा। दाहीकृतो हुताशश्च तस्मै कृष्णाय ते नमः। अतितेजः समुत्थाय तेजोरूपाय मूर्तये गुणश्रेष्ठनिर्गुणाय तस्मै कृष्णाय ते नमः। सर्वस्मै सर्वबीजाय सर्वेषामन्तरात्मने सर्वबन्धुस्वरूपाय तस्मै कृष्णाय ते नमः। इत्युक्त्वा पुरुतस्तस्यास्तस्थौ धर्मो जगद्गुरुः। राधाकृष्णाभ्यां नमः। अथ श्री सप्तश्लोकी गीता। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिं। स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च। रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः। सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। कविं पुराणमनुशासितारम् अणोरणीयां समनुस्मरेद्यः। सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात्। ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च। वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृदवेदविदेव चाहं। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु। मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। अथ श्री चतुःश्लोकी भागवतम्। अहमेवासमेवाग्रे नान्यद्यत्सदसत्परं पश्चादहं यदेतच्च यो वशिष्येत सोऽस्म्यहम्। ऋतेऽर्थं यत्प्रतीयेत न प्रतीयेत चात्मनि। तद्विद्या आत्मनो मायां यथा भासो यथा तमः। यथा महान्ति भूतानि भूतेषुच्चावचेष्वनु प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम्। एतावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः। अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा। अथ श्री एकश्लोकी रामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननमेतद्धि रामायणम्। अथ श्रीमन्नारायणाष्टाक्षरी स्तुतिः। ॐ नमो नारायणाय। नमः प्रणवार्थार्थ स्थूलसूक्ष्मक्षराक्षर व्यक्ताव्यक्तकलातीत ओंकाराय नमो नमः। नमो देवादिदेवाय देहसञ्चारहेतवे दैत्यसङ्घविनाशाय नकाराय नमो नमः। मोहनं विश्वरूपं च शिष्टाचारसुपोषितं मोहविध्वंसकं वन्दे मोकाराय नमो नमः। नारायणाय नव्याय नरसिंहाय नामिने नादाय नादिने तुभ्यं नाकाराय नमो नमः। रामचन्द्रं रघुपतिं पित्राज्ञापरिपालकं कौसल्यातनयं वन्दे राकाराय नमो नमः। यज्ञाय यज्ञगम्याय यज्ञरक्षाकराय च यज्ञाङ्गरूपिणे तुभ्यं यकाराय नमो नमः। अणाकारं लोकविख्यातं नानाजन्मफलप्रदं नानाभीष्टप्रदं वन्दे अणाकाराय नमो नमः। यज्ञकर्त्रे यज्ञभर्त्रे यज्ञरूपाय ते नमः। सुज्ञानगोचरायास्तु यकाराय नमो नमः। ओंकारमन्त्रसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओंकाराय नमो नमः। नारायणः परं ब्रह्म नारायणः परं तपः नारायणः परो देवः सर्वं नारायणः सदा। अथ श्री अच्युताष्टकम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दनं सन्दधे। विष्णवे जिष्णवे शङ्खिने चक्रिणे रुक्मिणी रागिणे जानकी जानये। वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने वंसिने ते नमः। कृष्ण गोविंद हे राम नारायण श्रीपते वासुदेवाजित श्रीनिधे। अच्युतानंत हे माधवाधोक्षज द्वारकानायक द्रौपदी रक्षक। राक्षसक्षोभितः सीतया शोभितो दण्डकारण्यभू पुण्यताकारणः। लक्ष्मणेनान्वितो वानरैः सेवितो गस्त्यसम्पूजितो राघवः पातु माम्। धेनुकारिष्टको निष्टकृद्वेषिणां केशिहा कंसहृद्वंशिकावादकः। पूतनाकोपकः सूरजाखिलनो बालगोपालकः पातु मां सर्वदा। विद्युदुद्योतवत् प्रस्फुरद्वाससं प्रावृडम्भोदवत् प्रोल्लसद्विग्रहम्। वन्यया मालया शोभितोरःस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे। कुञ्चितैः कुन्तलैर्भ्राजमानाननं रत्नमौलिं लसत् कुण्डलं गण्डयोः। हारकेयूरकं कङ्कणप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषः सस्पृहं। वृत्ततः सुन्दरं कर्तृविश्वम्भरस्तस्य वश्यो हरिर्जायते सत्वरम्। श्रीनारायणार्पणमस्तु। अथ श्री विष्णु मृत्युञ्जय स्तोत्रम्। ॐ नमो भगवते मृत्युञ्जयाय। ततो विष्णुवर्पितमना मार्कण्डेयो महामतिः तुष्टाव प्रणतो भूत्वा देवदेवं जनार्दनं। विष्णुनैवोपदिष्टं तु स्तोत्रं कर्णे महामनाः सम्भावितेन मनसा तेन तुष्टाव माधवम्। ॐ नमो भगवते वासुदेवाय। मार्कण्डेय उवाच। नारायणं सहस्राक्षं पद्मनाभं पुरातनं प्रणतोऽस्मि हृषीकेशं किं मे मृत्युः करिष्यति। गोविन्दं पुण्डरीकाक्षम् अनन्तमजमव्ययं केशवं च प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। वासुदेवं जगद्योनिं भानुवर्णमतीन्द्रियं दामोदरं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। शङ्खचक्रधरं देवं छन्नरूपिणमव्ययम् अधोक्षजं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। वाराहं वामनं विष्णुं नरसिंहं जनार्दनं माधवं च प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। पुरुषं पुष्करं पुण्यं क्षेमबीजं जगत्पतिं लोकनाथं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। भूतात्मानं महात्मानं जगद्योनिमयोनिजं विश्वरूपं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। सहस्रशिरसं देवं व्यक्ताव्यक्तं सनातनं महायोगं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। इत्युदीरितमाकर्ण्य स्तोत्रं तस्य महात्मनः। अपयातस्ततो मृत्युर्विष्णुदूतैश्च पीडितः इति तेन जितो मृत्युर्मार्कण्डेयेन धीमता। प्रसन्ने पुण्डरीकाक्षे नृसिंहे नास्ति दुर्लभं मृत्युञ्जयमिदं पुण्यं मृत्युप्रशमनं शुभं। मार्कण्डेयहितार्थाय स्वयं विष्णुरुवाचः। य इदं पठते भक्त्या त्रिकालं नियतः शुचिः नाकाले तस्य मृत्युः स्यान् नरस्याच्युतचेतसः। हृत्पद्ममध्ये पुरुषं पुराणं नारायणं शाश्वतमादिदेवं सञ्चित्य सूर्यादपि राजमानं मृत्युं स योगी जितवांस्तदैव। अथ श्री राधाकृष्ण स्तोत्रम्। धर्म उवाच। मातर्जानीहि मां धर्मं धर्मज्ञानां गुरुर्गुरुं परस्त्रीमातृबुद्धिं च कुर्वन्तं सन्ततं सति। अहं तवान्तर्विज्ञातुम् आगतस्तव सन्निधिं युष्माकं च मनो जाने तथापि दैवबोधितः। कृतं मे दमनं साध्वी न विरुद्धं यथोचितं शास्तिः समुत्पथस्थाना मीश्वरेण विनिर्मिता। धर्मं स्वधर्मं विज्ञातुं कालं कलयितुं क्षमः विधातारं संविधातुं तस्मै कृष्णाय ते नमः। संहर्तुं यः क्षमः काले संहर्तारं भवं विभुः स्रष्टारं लीलया स्रष्टुं तस्मै कृष्णाय ते नमः। शत्रुं विधातुं मित्रं च। प्रीतिं कलहं क्षमः। स्रष्टुं नष्टुं तदेवं च तस्मै कृष्णाय ते नमः। शापं प्रदातुं सर्वांश्च सुखदुःखवरान् क्षमः। सम्पदं विपदं यो हि तस्मै कृष्णाय ते नमः। प्रकृतिर्निर्मिता येन महाविष्णुश्च निर्मितः। ब्रह्मविष्णुमहेशाद्यास्तस्मै कृष्णाय ते नमः। येन शुक्लीकृतं क्षीरं जलं शीतं कृतं पुरा। दाहीकृतो हुताशश्च तस्मै कृष्णाय ते नमः। अतितेजः समुत्थाय तेजोरूपाय मूर्तये गुणश्रेष्ठनिर्गुणाय तस्मै कृष्णाय ते नमः। सर्वस्मै सर्वबीजाय सर्वेषामन्तरात्मने सर्वबन्धुस्वरूपाय तस्मै कृष्णाय ते नमः। इत्युक्त्वा पुरुतस्तस्यास्तस्थौ धर्मो जगद्गुरुः। राधाकृष्णाभ्यां नमः। अथ श्री सप्तश्लोकी गीता। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिं। स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च। रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः। सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। कविं पुराणमनुशासितारम् अणोरणीयां समनुस्मरेद्यः। सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात्। ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च। वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृदवेदविदेव चाहं। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु। मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। अथ श्री चतुःश्लोकी भागवतम्। अहमेवासमेवाग्रे नान्यद्यत्सदसत्परं पश्चादहं यदेतच्च यो वशिष्येत सोऽस्म्यहम्। ऋतेऽर्थं यत्प्रतीयेत न प्रतीयेत चात्मनि। तद्विद्या आत्मनो मायां यथा भासो यथा तमः। यथा महान्ति भूतानि भूतेषुच्चावचेष्वनु प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम्। एतावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः। अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा। अथ श्री एकश्लोकी रामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननमेतद्धि रामायणम्। अथ श्रीमन्नारायणाष्टाक्षरी स्तुतिः। ॐ नमो नारायणाय नमः। प्रणवार्थार्थ स्थूलसूक्ष्मक्षराक्षर व्यक्ताव्यक्तकलातीत ओंकाराय नमो नमः। नमो देवादिदेवाय। देहसञ्चारहेतवे दैत्यसङ्घविनाशाय नकाराय नमो नमः। मोहनं विश्वरूपं च शिष्टाचारसुपोषितं मोहविध्वंसकं वन्दे मोकाराय नमो नमः। नारायणाय नव्याय नरसिंहाय नामिने नादाय नादिने तुभ्यं नाकाराय नमो नमः। रामचन्द्रं रघुपतिं पित्राज्ञापरिपालकं कौसल्यातनयं वन्दे राकाराय नमो नमः। यज्ञाय यज्ञगम्याय यज्ञरक्षाकराय च यज्ञाङ्गरूपिणे तुभ्यं यकाराय नमो नमः। अणाकारं लोकविख्यातं नानाजन्मफलप्रदं नानाभीष्टप्रदं वन्दे अणाकाराय नमो नमः। यज्ञकर्त्रे यज्ञभर्त्रे यज्ञरूपाय ते नमः। सुज्ञानगोचरायास्तु यकाराय नमो नमः। ओंकारमन्त्रसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओंकाराय नमो नमः। नारायणः परं ब्रह्म नारायणः परं तपः नारायणः परो देवः सर्वं नारायणः सदा। अथ श्री अच्युताष्टकम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दनं सन्दधे। विष्णवे जिष्णवे शङ्खिने चक्रिणे रुक्मिणी रागिणे जानकी जानये। वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने वंसिने ते नमः। कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवाजित श्रीनिधे। अच्युतानन्त हे माधवाधोक्षज द्वारकानायक द्रौपदी रक्षक। राक्षसक्षोभितः सीतया शोभितो दण्डकारण्यभू पुण्यताकारणः। लक्ष्मणेनान्वितो वानरैः सेवितो गस्त्यसम्पूजितो राघवः पातु माम्। धेनुकारिष्टको निष्टकृद्वेषिणां केशिहा कंसहृद्वंशिकावादकः। पूतनाकोपकः सूरजाखिलनो बालगोपालकः पातु मां सर्वदा। विद्युदुद्योतवत् प्रस्फुरद्वाससं प्रावृडम्भोदवत् प्रोल्लसद्विग्रहम्। वन्यया मालया शोभितोरःस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे। कुञ्चितैः कुन्तलैर्भ्राजमानाननं रत्नमौलिं लसत् कुण्डलं गण्डयोः। हारकेयूरकं कङ्कणप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषः सस्पृहं। वृत्ततः सुन्दरं कर्तृविश्वम्भरस्तस्य वश्यो हरिर्जायते सत्वरम्। श्रीनारायणार्पणमस्तु। अथ श्री विष्णु मृत्युञ्जय स्तोत्रम्। ॐ नमो भगवते मृत्युञ्जयाय। ततो विष्णुवर्पितमना मार्कण्डेयो महामतिः तुष्टाव प्रणतो भूत्वा देवदेवं जनार्दनं। विष्णुनैवोपदिष्टं तु स्तोत्रं कर्णे महामनाः सम्भावितेन मनसा तेन तुष्टाव माधवम्। ॐ नमो भगवते वासुदेवाय। मार्कण्डेय उवाच। नारायणं सहस्राक्षं पद्मनाभं पुरातनं प्रणतोऽस्मि हृषीकेशं किं मे मृत्युः करिष्यति। गोविन्दं पुण्डरीकाक्षम् अनन्तमजमव्ययं केशवं च प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। वासुदेवं जगद्योनिं भानुवर्णमतीन्द्रियं दामोदरं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। शङ्खचक्रधरं देवं छन्नरूपिणमव्ययम् अधोक्षजं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। वाराहं वामनं विष्णुं नरसिंहं जनार्दनं माधवं च प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। पुरुषं पुष्करं पुण्यं क्षेमबीजं जगत्पतिं लोकनाथं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। भूतात्मानं महात्मानं जगद्योनिमयोनिजं विश्वरूपं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। सहस्रशिरसं देवं व्यक्ताव्यक्तं सनातनं महायोगं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। इत्युदीरितमाकर्ण्य स्तोत्रं तस्य महात्मनः। अपयातस्ततो मृत्युर्विष्णुदूतैश्च पीडितः इति तेन जितो मृत्युर्मार्कण्डेयेन धीमता। प्रसन्ने पुण्डरीकाक्षे नृसिंहे नास्ति दुर्लभं मृत्युञ्जयमिदं पुण्यं मृत्युप्रशमनं शुभं। मार्कण्डेयहितार्थाय स्वयं विष्णुरुवाचः। य इदं पठते भक्त्या त्रिकालं नियतः शुचिः नाकाले तस्य मृत्युः स्यान् नरस्याच्युतचेतसः। हृत्पद्ममध्ये पुरुषं पुराणं नारायणं शाश्वतमादिदेवं सञ्चित्य सूर्यादपि राजमानं मृत्युं स योगी जितवांस्तदैव। अथ श्री राधाकृष्ण स्तोत्रम्। धर्म उवाच। मातर्जानीहि मां धर्मं धर्मज्ञानां गुरुर्गुरुं परस्त्रीमातृबुद्धिं च कुर्वन्तं सन्ततं सति। अहं तवान्तर्विज्ञातुम् आगतस्तव सन्निधिं युष्माकं च मनो जाने तथापि दैवबोधितः। कृतं मे दमनं साध्वी न विरुद्धं यथोचितं शास्तिः समुत्पथस्थानामीश्वरेण विनिर्मिता। धर्मं स्वधर्मं विज्ञातुं कालं कलयितुं क्षमः विधातारं संविधातुं तस्मै कृष्णाय ते नमः। संहर्तुं यः क्षमः काले संहर्तारं भवं विभुः। स्रष्टारं लीलया स्रष्टुं तस्मै कृष्णाय ते नमः। शत्रुं विधातुं मित्रं च सुप्रीतिं कलहं क्षमः। स्रष्टुं नष्टुं तदेवं च तस्मै कृष्णाय ते नमः। शापं प्रदातुं सर्वांश्च सुखदुःखवरान् क्षमः। सम्पदं विपदं यो हि तस्मै कृष्णाय ते नमः। प्रकृतिर्निर्मिता येन महाविष्णुश्च निर्मितः। ब्रह्मविष्णुमहेशाद्यास्तस्मै कृष्णाय ते नमः। येन शुक्लीकृतं क्षीरं जलं शीतं कृतं पुरा। दाहीकृतो हुताशश्च तस्मै कृष्णाय ते नमः। अतितेजः समुत्थाय तेजोरूपाय मूर्तये गुणश्रेष्ठनिर्गुणाय तस्मै कृष्णाय ते नमः। सर्वस्मै सर्वबीजाय सर्वेषामन्तरात्मने सर्वबन्धुस्वरूपाय तस्मै कृष्णाय ते नमः। इत्युक्त्वा पुरुतस्तस्यास्तस्थौ धर्मो जगद्गुरुः। राधाकृष्णाभ्यां नमः। अथ श्री सप्तश्लोकी गीता। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिं। स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च। रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः। सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। कविं पुराणमनुशासितारम् अणोरणीयां समनुस्मरेद्यः। सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात्। ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च। वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृदवेदविदेव चाहं। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु। मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। अथ श्री चतुःश्लोकी भागवतम्। अहमेवासमेवाग्रे नान्यद्यत्सदसत्परं पश्चादहं यदेतच्च यो वशिष्येत सोऽस्म्यहम्। ऋतेऽर्थं यत्प्रतीयेत न प्रतीयेत चात्मनि। तद्विद्या आत्मनो मायां यथा भासो यथा तमः। यथा महान्ति भूतानि भूतेषुच्चावचेष्वनु प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम्। एतावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः। अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा। अथ श्री एकश्लोकी रामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननमेतद्धि रामायणम्। अथ श्रीमन्नारायणाष्टाक्षरी स्तुतिः। ॐ नमो नारायणाय नमः। प्रणवार्थार्थ। स्थूलसूक्ष्मक्षराक्षर व्यक्ताव्यक्तकलातीत ओंकाराय नमो नमः। नमो देवादिदेवाय देहसञ्चारहेतवे दैत्यसङ्घविनाशाय नकाराय नमो नमः। मोहनं विश्वरूपं च शिष्टाचारसुपोषितं मोहविध्वंसकं वन्दे मोकाराय नमो नमः। नारायणाय नव्याय नरसिंहाय नामिने नादाय नादिने तुभ्यं नाकाराय नमो नमः। रामचन्द्रं रघुपतिं पित्राज्ञापरिपालकं कौसल्यातनयं वन्दे राकाराय नमो नमः। यज्ञाय यज्ञगम्याय यज्ञरक्षाकराय च यज्ञाङ्गरूपिणे तुभ्यं यकाराय नमो नमः। अणाकारं लोकविख्यातं नानाजन्मफलप्रदं नानाभीष्टप्रदं वन्दे अणाकाराय नमो नमः। यज्ञकर्त्रे यज्ञभर्त्रे यज्ञरूपाय ते नमः। सुज्ञानगोचरायास्तु यकाराय नमो नमः। ओंकारमन्त्रसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओंकाराय नमो नमः। नारायणः परं ब्रह्म नारायणः परं तपः नारायणः परो देवः सर्वं नारायणः सदा। अथ श्री अच्युताष्टकम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दनं सन्दधे। विष्णवे जिष्णवे शङ्खिने चक्रिणे रुक्मिणी रागिणे जानकी जानये। वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने वंसिने ते नमः। कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवाजित श्रीनिधे। अच्युतानन्त हे माधवाधोक्षज द्वारकानायक द्रौपदी रक्षक। राक्षसक्षोभितः सीतया शोभितो दण्डकारण्यभू पुण्यताकारणः। लक्ष्मणेनान्वितो वानरैः सेवितो गस्त्यसम्पूजितो राघवः पातु माम्। धेनुकारिष्टको निष्ठकृद्वेषिणां केशिहा कंसहृद्वंशिकावादकः। पूतनाकोपकः सूरजाखिलनो बालगोपालकः पातु मां सर्वदा। विद्युदुद्योतवत् प्रस्फुरद्वाससं प्रावृडम्भोदवत् प्रोल्लसद्विग्रहम्। वन्यया मालया शोभितो रहस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे। कुञ्चितैः कुन्तलैर्भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयोः। हारकेयूरकं कङ्कणप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषः सस्पृहं। वृत्ततः सुन्दरं कर्तृविश्वम्भरस्तस्य वश्यो हरिर्जायते सत्वरम्। श्रीनारायणार्पणमस्तु। अथ श्री विष्णु मृत्युञ्जय स्तोत्रम्। ॐ नमो भगवते मृत्युञ्जयाय। ततो विष्णुवर्पितमना मार्कण्डेयो महामतिः तुष्टाव प्रणतो भूत्वा देवदेवं जनार्दनं। विष्णुनैवोपदिष्टं तु स्तोत्रं कर्णे महामनाः सम्भावितेन मनसा तेन तुष्टाव माधवम्। ॐ नमो भगवते वासुदेवाय। मार्कण्डेय उवाच। नारायणं सहस्राक्षं पद्मनाभं पुरातनं प्रणतोऽस्मि हृषीकेशं किं मे मृत्युः करिष्यति। गोविन्दं पुण्डरीकाक्षं अनन्तमजमव्ययं केशवं च प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। वासुदेवं जगद्योनिं भानुवर्णमतीन्द्रियं दामोदरं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। शङ्खचक्रधरं देवं छन्नरूपिणमव्ययम् अधोक्षजं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। वाराहं वामनं विष्णुं नरसिंहं जनार्दनं माधवं च प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। पुरुषं पुष्करं पुण्यं क्षेमबीजं जगत्पतिं लोकनाथं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। भूतात्मानं महात्मानं जगद्योनिमयोनिजं विश्वरूपं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। सहस्रशिरसं देवं व्यक्ताव्यक्तं सनातनं महायोगं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। इत्युदीरितमाकर्ण्य स्तोत्रं तस्य महात्मनः अपयातस्ततो मृत्युर्विष्णुदूतैश्च पीडितः। इति तेन जितो मृत्युर्मार्कण्डेयेन धीमता। प्रसन्ने पुण्डरीकाक्षे नृसिंहे नास्ति दुर्लभं मृत्युञ्जयमिदं पुण्यं मृत्युप्रशमनं शुभं। मार्कण्डेयहितार्थाय स्वयं विष्णुरुवाचः। य इदं पठते भक्त्या त्रिकालं नियतः शुचिः नाकाले तस्य मृत्युः स्यान् नरस्याच्युतचेतसः। हृत्पद्ममध्ये पुरुषं पुराणं नारायणं शाश्वतमादिदेवं सञ्चित्य सूर्यादपि राजमानं मृत्युं स योगी जितवांस्तदैव। अथ श्री राधाकृष्ण स्तोत्रम्। धर्म उवाच। मातर्जानीहि मां धर्मं धर्मज्ञानां गुरुर्गुरुं परस्त्रीमातृबुद्धिं च कुर्वन्तं सन्ततं सति। अहं तवान्तर्विज्ञातुम् आगतस्तव सन्निधिं युष्माकं च मनो जाने तथापि दैवबोधितः। कृतं मे दमनं साध्वी न विरुद्धं यथोचितं शास्तिः समुत्पथस्थानामीश्वरेण विनिर्मिता। धर्मं स्वधर्मं विज्ञातुं कालं कलयितुं क्षमः विधातारं संविधातुं तस्मै कृष्णाय ते नमः। संहर्तुं यः क्षमः काले संहर्तारं भवं विभुः। स्रष्टारं लीलया स्रष्टुं तस्मै कृष्णाय ते नमः। शत्रुं विधातुं मित्रं च सुप्रीतिं कलहं क्षमः। स्रष्टुं नष्टुं तदेवं च तस्मै कृष्णाय ते नमः। शापं प्रदातुं सर्वांश्च सुखदुःखवरान् क्षमः। सम्पदं विपदं यो हि तस्मै कृष्णाय ते नमः। प्रकृतिर्निर्मिता येन महाविष्णुश्च निर्मितः। ब्रह्मविष्णुमहेशाद्यास्तस्मै कृष्णाय ते नमः। येन शुक्लीकृतं क्षीरं जलं शीतं कृतं पुरा। दाहीकृतो हुताशश्च तस्मै कृष्णाय ते नमः। अतितेजः समुत्थाय तेजोरूपाय मूर्तये। गुणश्रेष्ठनिर्गुणाय तस्मै कृष्णाय ते नमः। सर्वस्मै सर्वबीजाय सर्वेषामन्तरात्मने। सर्वबन्धुस्वरूपाय तस्मै कृष्णाय ते नमः। इत्युक्त्वा पुरुतस्तस्यास्तस्थौ धर्मो जगद्गुरुः। राधाकृष्णाभ्यां नमः। अथ श्री सप्तश्लोकी गीता। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन्। यः प्रयाति त्यजन् देहं स याति परमां गतिं। स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च। रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः। सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं। सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। कविं पुराणमनुशासितारम् अणोरणीयां समनुस्मरेद्यः। सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात्। ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च। वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृदवेदविदेव चाहं। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु। मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। अथ श्री चतुः श्लोकी भागवतम्। अहमेवासमेवाग्रे नान्यद्यत्सदसत्परं। पश्चादहं यदेतच्च यो वशिष्येत सोऽस्म्यहम्। ऋतेऽर्थं यत्प्रतीयेत न प्रतीयेत चात्मनि। तद्विद्या आत्मनो मायां यथा भासो यथा तमः। यथा महान्ति भूतानि भूतेषुच्चावचेष्वनु। प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम्। एतावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः। अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा। अथ श्री एकश्लोकी रामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं। पश्चाद्रावणकुम्भकर्णहननमेतद्धि रामायणम्। अथ श्रीमन्नारायणाष्टाक्षरी स्तुतिः। ॐ नमो नारायणाय। नमः प्रणवार्थार्थ स्थूलसूक्ष्मक्षराक्षर व्यक्ताव्यक्तकलातीत ओंकाराय नमो नमः। नमो देवादिदेवाय देहसञ्चारहेतवे दैत्यसङ्घविनाशाय नकाराय नमो नमः। मोहनं विश्वरूपं च शिष्टाचारसुपोषितं मोहविध्वंसकं वन्दे मोकाराय नमो नमः। नारायणाय नव्याय नरसिंहाय नामिने नादाय नादिने तुभ्यं नाकाराय नमो नमः। रामचन्द्रं रघुपतिं पित्राज्ञापरिपालकं कौसल्यातनयं वन्दे राकाराय नमो नमः। यज्ञाय यज्ञगम्याय यज्ञरक्षाकराय च यज्ञाङ्गरूपिणे तुभ्यं यकाराय नमो नमः। अणाकारं लोकविख्यातं नानाजन्मफलप्रदं नानाभीष्टप्रदं वन्दे अणाकाराय नमो नमः। यज्ञकर्त्रे यज्ञभर्त्रे यज्ञरूपाय ते नमः। सुज्ञानगोचरायास्तु यकाराय नमो नमः। ओंकारमन्त्रसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओंकाराय नमो नमः। नारायणः परं ब्रह्म नारायणः परं तपः नारायणः परो देवः सर्वं नारायणः सदा। अथ श्री अच्युताष्टकम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितं इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दनं सन्दधे। विष्णवे जिष्णवे शङ्खिने चक्रिणे रुक्मिणी रागिणे जानकी जानये। वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने वंसिने ते नमः। कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवाजित श्रीनिधे। अच्युतानन्त हे माधवाधोक्षज द्वारकानायक द्रौपदी रक्षक। राक्षसक्षोभितः सीतया शोभितो दण्डकारण्यभू पुण्यताकारणः। लक्ष्मणेनान्वितो वानरैः सेवितो गस्त्यसम्पूजितो राघवः पातु माम्। धेनुकारिष्टको निष्ठकृद्वेषिणां केशिहा कंसहृद्वंशिकावादकः। पूतनाकोपकः सूरजाखिलनो बालगोपालकः पातु मां सर्वदा। विद्युदुद्योतवत् प्रस्फुरद्वाससं प्रावृडम्भोदवत् प्रोल्लसद्विग्रहम्। वन्यया मालया शोभितोरःस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे। कुञ्चितैः कुन्तलैर्भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयोः हारकेयूरकं कङ्कणप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषः सस्पृहं वृत्ततः सुन्दरं कर्तृविश्वम्भरस्तस्य वश्यो हरिर्जायते सत्वरम्। श्रीनारायणार्पणमस्तु। अथ श्री विष्णु मृत्युञ्जय स्तोत्रम्। ॐ नमो भगवते मृत्युञ्जयाय। ततो विष्णुवर्पितमना मार्कण्डेयो महामतिः तुष्टाव प्रणतो भूत्वा देवदेवं जनार्दनं विष्णुनैवोपदिष्टं तु स्तोत्रं कर्णे महामनाः सम्भावितेन मनसा तेन तुष्टाव माधवम्। ॐ नमो भगवते वासुदेवाय। मार्कण्डेय उवाच। नारायणं सहस्राक्षं पद्मनाभं पुरातनं प्रणतोऽस्मि हृषीकेशं किं मे मृत्युः करिष्यति। गोविन्दं पुण्डरीकाक्षं अनन्तमजमव्ययं केशवं च प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। वासुदेवं जगद्योनिं भानुवर्णमतीन्द्रियं दामोदरं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। शङ्खचक्रधरं देवं छन्नरूपिणमव्ययम् अधोक्षजं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। वाराहं वामनं विष्णुं नरसिंहं जनार्दनं माधवं च प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। पुरुषं पुष्करं पुण्यं क्षेमबीजं जगत्पतिं लोकनाथं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। भूतात्मानं महात्मानं जगद्योनिमयोनिजं विश्वरूपं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। सहस्रशिरसं देवं व्यक्ताव्यक्तं सनातनं महायोगं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। इत्युदीरितमाकर्ण्य स्तोत्रं तस्य महात्मनः अपयातस्ततो मृत्युर्विष्णुदूतैश्च पीडितः इति तेन जितो मृत्युर्मार्कण्डेयेन धीमता। प्रसन्ने पुण्डरीकाक्षे नृसिंहे नास्ति दुर्लभं मृत्युञ्जयमिदं पुण्यं मृत्युप्रशमनं शुभं। मार्कण्डेयहितार्थाय स्वयं विष्णुरुवाचः। य इदं पठते भक्त्या त्रिकालं नियतः शुचिः नाकाले तस्य मृत्युः स्यान् नरस्याच्युतचेतसः। हृत्पद्ममध्ये पुरुषं पुराणं नारायणं शाश्वतमादिदेवं सञ्चित्य सूर्यादपि राजमानं मृत्युं स योगी जितवांस्तदैव। अथ श्री राधाकृष्ण स्तोत्रम्। धर्म उवाच। मातर्जानीहि मां धर्मं धर्मज्ञानां गुरुर्गुरुं परस्त्रीमातृबुद्धिं च कुर्वन्तं सन्ततं सति। अहं तवान्तर्विज्ञातुम् आगतस्तव सन्निधिं युष्माकं च मनो जाने तथापि दैवबोधितः। कृतं मे दमनं साध्वी न विरुद्धं यथोचितं शास्तिः समुत्पथस्थाना मीश्वरेण विनिर्मिता। धर्मं स्वधर्मं विज्ञातुं कालं कलयितुं क्षमः। विधातारं संविधातुं तस्मै कृष्णाय ते नमः। संहर्तुं यः क्षमः काले संहर्तारं भवं विभुः। स्रष्टारं लीलया स्रष्टुं तस्मै कृष्णाय ते नमः। शत्रुं विधातुं मित्रं च सुप्रीतिं कलहं क्षमः। स्रष्टुं नष्टुं तदेवं च तस्मै कृष्णाय ते नमः। शापं प्रदातुं सर्वांश्च सुखदुःखवरान् क्षमः। सम्पदं विपदं यो हि तस्मै कृष्णाय ते नमः। प्रकृतिर्निर्मिता येन महाविष्णुश्च निर्मितः। ब्रह्मविष्णुमहेशाद्यास्तस्मै कृष्णाय ते नमः। येन शुक्लीकृतं क्षीरं जलं शीतं कृतं पुरा। दाहीकृतो हुताशश्च तस्मै कृष्णाय ते नमः। अतितेजः समुत्थाय तेजोरूपाय मूर्तये। गुणश्रेष्ठनिर्गुणाय तस्मै कृष्णाय ते नमः। सर्वस्मै सर्वबीजाय सर्वेषामन्तरात्मने। सर्वबन्धुस्वरूपाय तस्मै कृष्णाय ते नमः। इत्युक्त्वा पुरुतस्तस्यास्तस्थौ धर्मो जगद्गुरुः। राधाकृष्णाभ्यां नमः। अथ श्री सप्तश्लोकी गीता। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन्। यः प्रयाति त्यजन् देहं स याति परमां गतिं। स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च। रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः। सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं। सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। कविं पुराणमनुशासितारम् अणोरणीयां समनुस्मरेद्यः। सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात्। ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च। वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृदवेदविदेव चाहं। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु। मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। अथ श्री चतुः श्लोकी भागवतम्। अहमेवासमेवाग्रे नान्यद्यत्सदसत्परं। पश्चादहं यदेतच्च यो वशिष्येत सोऽस्म्यहम्। ऋतेऽर्थं यत्प्रतीयेत न प्रतीयेत चात्मनि। तद्विद्या आत्मनो मायां यथा भासो यथा तमः। यथा महान्ति भूतानि भूतेषुच्चावचेष्वनु। प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम्। एतावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः। अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा। अथ श्री एकश्लोकी रामायणम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं। वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं। बालीनिग्रहणं समुद्रतरणं। लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननमेतद्धि रामायणम्। अथ श्रीमन्नारायणाष्टाक्षरी स्तुतिः। ॐ नमो नारायणाय। नमः प्रणवार्थार्थ स्थूलसूक्ष्मक्षराक्षर व्यक्ताव्यक्तकलातीत ओंकाराय नमो नमः। नमो देवादिदेवाय देहसञ्चारहेतवे दैत्यसङ्घविनाशाय नकाराय नमो नमः। मोहनं विश्वरूपं च शिष्टाचारसुपोषितं मोहविध्वंसकं वन्दे मोकाराय नमो नमः। नारायणाय नव्याय नरसिंहाय नामिने नादाय नादिने तुभ्यं नाकाराय नमो नमः। रामचन्द्रं रघुपतिं पित्राज्ञापरिपालकं कौसल्यातनयं वन्दे राकाराय नमो नमः। यज्ञाय यज्ञगम्याय यज्ञरक्षाकराय च यज्ञाङ्गरूपिणे तुभ्यं यकाराय नमो नमः। अणाकारं लोकविख्यातं नानाजन्मफलप्रदं नानाभीष्टप्रदं वन्दे अणाकाराय नमो नमः। यज्ञकर्त्रे यज्ञभर्त्रे यज्ञरूपाय ते नमः। सुज्ञानगोचरायास्तु यकाराय नमो नमः। ओंकारमन्त्रसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओंकाराय नमो नमः। नारायणः परं ब्रह्म नारायणः परं तपः नारायणः परो देवः सर्वं नारायणः सदा। अथ श्री अच्युताष्टकम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितं इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दनं सन्दधे। विष्णवे जिष्णवे शङ्खिने चक्रिणे रुक्मिणी रागिणे जानकी जानये। वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने वंसिने ते नमः। कृष्ण गोविंद हे राम नारायण श्रीपते वासुदेवाजित श्रीनिधे। अच्युतानंत हे माधवाधोक्षज द्वारकानायक द्रौपदी रक्षक। राक्षसक्षोभितः सीतया शोभितो दण्डकारण्यभू पुण्यताकारणः। लक्ष्मणेनान्वितो वानरैः सेवितो गस्त्यसम्पूजितो राघवः पातु माम्। धेनुकारिष्टको निष्ठकृद्वेषिणां केशिहा कंसहृद्वंशिकावादकः। पूतनाकोपकः सूरजाखिलनो बालगोपालकः पातु मां सर्वदा। विद्युदुद्योतवत् प्रस्फुरद्वाससं प्रावृडम्भोदवत् प्रोल्लसद्विग्रहम्। वन्यया मालया शोभितोरःस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे। कुञ्चितैः कुन्तलैर्भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयोः। हारकेयूरकं कङ्कणप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषः सस्पृहं। वृत्ततः सुन्दरं कर्तृविश्वम्भरस्तस्य वश्यो हरिर्जायते सत्वरम्। श्रीनारायणार्पणमस्तु।